ओम श्री गुरुभ्यो नमः। हरिः ओम। शुक्लांबरधरौ विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। अथ ध्यानम्। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं प्रथमं दशकं श्रीभगवन्महिमानुवर्णनम्। सान्द्रानन्दावबोधात्मकमनुपमितं कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्म तत्त्वं तत्तावत् भाति साक्षात् गुरुपवनपुरे हन्तभाग्यं जनानाम्। एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलभ्ये यदन्यत् तन्वा वाचा धिया वा भजति बत जनः क्षुद्रतैव स्फुटेयम्। एते तावत् वयन्तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनं गुरुपवनपुराधीशमेवाश्रयामः। सत्त्वय्यत्तत्पराभ्यामपरिकलनतो निर्मलं तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरिति बहुशः श्रूयते व्यासवाक्यम्। तत्स्वच्छद्वाद्यदच्छादित्परसुखचिद्गर्भनिर्भासरूपम् तस्मिन् धन्यारमन्ते श्रुतिमतिमधुरे सुग्रहे विग्रहे ते निष्कम्पे नित्यपूर्णे निरवधि परमानन्दपीयूषरूपे निर्लीनानेकमुक्तावलिसुभगतमे निर्मल ब्रह्म सिन्धौ कल्लोलोल्लासतुल्यं खलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचस्त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामीक्षणाख्या तेनैवोदेति लीना प्रकृतिरसति कल्पापि कल्पादिकाले तस्या संशुद्धमंशं कमपि तमतिरोधायकं सत्त्वरूपं सत्त्वं धृत्वा दधासि स्वमहिमविभवा कुण्ठवैकुण्ठरूपम् तत्ते प्रत्यग्रधाराधरललितकलायावलीकेलिकारं लावण्यस्यैकसारं सुकृतिजनदृशां पूर्णपुण्यावतारम् लक्ष्मीनिःशङ्कलीलानिलयनममृतस्यन्दसन्दोहमन्तः सिञ्चत्सञ्चिन्तकानां वपुरनुकलये मारुतागारनाथ। कष्टादे सृष्टिचेष्टा
बहुतरभवखेदावहा जीवभाजाम् इत्येवं पूर्वमालोचितमजितमया नैवमद्याभिजाने नो चेज्जीवा कथौ वा मधुरतरमिदं त्वद्वपुश्चिद्रसार्द्रम् नेत्रैः श्रोत्रैश्च पीत्वा परमरससुधाम्बोधिपूरे रमेरन् नम्राणां सन्निधत्ते सततमपि पुरस्तैरनभ्यर्थितानभ्यर्थानकामानजस्रं वितरति परमानन्दसान्द्रां गतिं च इत्थन्निःशेषलभ्यो निरवधिकफलः पारिजातो हरे त्वं क्षुद्रन्तं शक्रवाटी द्रुममभिलषति व्यर्थमर्थिव्रजोऽयम् कारुण्यात् काममन्यन् ददति खलु परे स्वात्मतस्त्वौ विशेषात् ऐश्वर्यादीशतेऽन्ये जगति परजने स्वात्मनोऽपीश्वरस्त्वं त्वय्युच्चैरारमन्ति प्रतिपदमधुरे चेतनास्फीतभाग्याः त्वं चात्मा राम एवेत्यतुलगुणगणाधार शौर्ये नमस्ते ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वतेजोहराणां तेजः संहारि वीर्यं विमलमपि यशो निःस्पृहैश्चोपगीतम् अङ्गासङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता तत्त्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि इति श्रीमन्नारायणीये भगवन्महिमानुवर्णनं नाम प्रथमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वितीयं दशकं श्रीभगवद्रूपवर्णनम् सूर्यस्पर्धिकिरीटमूर्ध्वतिलकप्रोद्भासि फालान्तरम् कारुण्याकुलनेत्रमाद्रहसितोल्लासं सुनासापुटम् गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभम् त्वद्रूपौवनमाल्यहारपटल श्रीवत्सदीप्रं भजे केयूराङ्गदकङ्कणोत्तममहारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्गेरुहां काञ्चित् काञ्चन काञ्चिलाञ्छितलसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो तत्तादृङ्मथुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरन्नास्ते स्वभक्तेष्वपि तेनास्याबत कष्टमच्युत विभो त्वद्रूपमानोज्ञकप्रेमस्थैर्यमयाद चापलबलात् चापल्यवार्तोदभूत् लक्ष्मीस्तावकरामणीयकहृतैवेयं परेष्वस्थिरेत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादराम् एवं भूतमनोज्ञता नवसुधा निष्यन्द सन्दोहनम्
त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वता सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतबाष्पविसरैरानन्दमूर्च्छोद्भवैः एवं भूततया हि भक्त्यभिहितो योगः स योगद्वयात् कर्मज्ञानमयात् भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्या रमावल्लभ निष्कामन्नियतस्वधर्मचरणं यत्कर्म योगाभितं तद्दूरेत्यफलय्यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्यन्मलाः बोधे भक्तिपथेऽथवापि चितता मायान्ति किं तावता क्लिष्ट्वा तर्कपथे परन्तव वपुर्ब्रह्माख्यमन्ये पुनः चित्तार्द्रत्वमु चित्तार्द्रत्व चित्तार्द्रत्वमूर्ते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्वती सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेम प्रौढिरसार्द्रता द्रुततरं वातालयाधीश्वर इति श्रीमन्नारायणीये श्रीभगवद्रूपवर्णनं नाम द्वितीयं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ तृतीयं दशकं भक्तस्वरूपवर्णनं भक्तिप्रार्थना च पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपन्ते वरद कथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान्मन्ये समधिगत सर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरु दया भवत्पाजाम्भोजस्मरणरसिको नाम निवहान् अहं गायं कुहचन विवक्ष्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यन्तनुभृताम् मदीयक्लेशौघप्रशमनदशा नाम कियती न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिता न के लोकेऽस्मिन्ननिशमयि शोकाभिरहिताः भवद्भक्ता मुक्ता सुखगतिमसक्ता विदधते मुनिप्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोजस्मरणविरुजो नारदमुखाः चरन्ति शस्वैरं सततपरिनिर्भातपरचित् सदानन्दाद्वैतप्रसरपरिमग्नः किमपरम् भवद्भक्तिस्फीता भवतु मम सैव प्रशमयेत् अशेषक्लेशौ खन्न खलु हृदि सन्देहकणिका न चेद्व्यासस्योक्तिस्तव च वचनन्नैगमवचः भवेन्मिथ्यारथ्या पुरुषवचनप्रायमखिलम्
भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा चेत् अखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन् महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरम् विधूय क्लेशान् मे कुरु चरणयुग्मन् धृतरसं भवक्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोके नयनमथ ते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते प्रभूतातिव्याधिप्रसभचलिते मामकहृदि त्वदीयन्तद्रूपं परमसुखचिद्रूपमुदीयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडापरिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवस्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगदभारं प्रशमयन् भवद्भक्तोत्तंसं झटिति कुरु मां सदमन किमुक्तैर्भूयोभिस्तव हि करुणायावदुदीया दहन्तावद्देव प्रहितविविधार्थप्रलपितः पुरः क्लृप्ते पादे वरद तव नेष्यामि दिवसान् यथा शक्तिव्यक्तन्नतिनुतिनिषेवा विरचयन् इति श्रीमन्नारायणीये भक्तस्वरूपवर्णनं भक्तिप्रार्थना चेति तृतीयं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं च कल्यतां मम कुरुष्व तावती कल्यते भवदुपासनय्यया स्पष्टमष्टविधयोगचर्यया पुष्टया श्रुतवस्तुष्टिमाप्नुया ब्रह्मचर्यदृढता ब्रह्मचर्यदृढता ब्रह्मचर्यदृढतादिभिर्यमैराप्लवादिनियमैश्च पाविताः कुर्महे दृढममी सुखासनं पङ्कजाद्यमपि वा भवत्पराः तारमन्तर्नुचिन्त्य सन्ततं प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादथापहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटे वपुषिते प्रयत्नतः धारयेमधिषणा मुहुर्मुहुः तेन भक्तिरसमन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वद्वपुःसुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरता हृतात्मना सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि देव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेम हि च धारणादिकम् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्गताः सञ्चरेम शुकनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैरुन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्
सन्त्यजन्नथः लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्ततः सार्थमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैरुत्तरायणजुषा च दैवतैः प्रापितोरविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोऽथ महरालये यदा शेषवक्त्रदहनोष्मणार्ध्यते ईयते भवदुपाश्रयस्तदा वेथसः पदमतः पुरैव वा तत्र वा तव पदेऽथवा वसन् प्राकृतप्रलय एति मुक्तता स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महो निलद्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमीदृशी व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम् इति श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनं योगसिद्धिवर्णनं चेति चतुर्थं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ पञ्चमं दशकं विराट्पुरुषोत्पत्तिवर्णनम् व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायालयम् नो मृत्तिश्च तदामृतं च समभूना नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यतः किल परानन्दप्रकाशात्मना कालः कर्म गुणाश्च जीवनिवहा विश्वं च कार्यौ विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनता माययुः तेषां नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठता नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवं च द्विपरार्थकालविगता वीक्षांसृक्षात्मिका बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता भवता सञ्चोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुज्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानः स्वयं जीवेऽस्मिन् खलु जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोध निष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसौ सम्पुष्टं त्रिगुणैस्तमोति बहुलं विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमा त्रिविधता मासाद्य वैकारिकः भूयस्तैजसतामसाविति भवन्नाद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनः वह्नीन्द्राच्युत
वह्नीन्द्राच्युतमित्रकान् विधुविधिः श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विभो तव बलात् सत्त्वांशवैवासृजत् जातस्तैजसतो दशेन्द्रियगणस्तत्तामसांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते शब्दो जनित्तत्त्वद्बलात् शब्दाद् व्योम ततः ससर्जित विभो स्पर्शन् ततो मारुतम् तस्माद्रूपमतो महोत च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनादाद्याद्यधर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषेकुर्भुवनाण्डनिर्मितिविधौ देवैरमीभिस्तदा त्वन्नानाविधसूक्तिभिर्नुत गुणस्तत्त्वान्यमून्याविशन् चेष्टाशक्तिमुदीर्य तानि घटयन् हैरण्यमण्डौ व्यथाः अण्डन्तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगद्रूपौ विराडाह्वयम् साहस्रैकरपादमूर्धनिवहैर्निःशेषजीवात्मकः निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वमयात् इति श्रीमन्नारायणीये विराट् पुरुषोत्पत्तिवर्णनं नाम पञ्चमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्ठं दशकं विराट् देहस्य जगदात्मवर्णनम् एवं चतुर्दश जगन्मयताङ्गतस्य पातालमीश तव पादतलौ वदन्ति पादोऽध्वदेशमपि देवरसातलन्ते गुल्फद्वयं खलु महातलमद्भुतात्मन् जङ्घे तलातलमथो सुतलं च जानु किञ्चोरुभागयुगलौ वितलातले द्वे शोणीतलं जगनमम्बरमङ्गनाभिः वक्षश्च शक्रनिलयस्तव चक्रपाणि दीवामहस्तव मुखं च जनस्तपस्तु फालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदाश्रितैरप्यन्यैर्निबद्धवपुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वर विश्वकन्द छन्दांसि केशव घनास्तव केशपाशाः उल्लासि चिल्लियुगलन् द्रुहिणस्य गेहं पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशो श्रीयुगलौ कर्णौ दिशोऽश्वियुगलन् तव नासिके द्वे लोभत्रपे च भगवन्नथरोत्तरोष्ठौ तारागणश्च दशनाशमनश्च दंष्ट्रा मायाविलासहसितं श्वसितं समीरः जिह्वाजलौ वचनमीश शकुन्तपङ्क्तिः सिद्धादयस्वरगणा मुखरन्ध्रमग्निः देवाभुजास्तनयुगं तव धर्मदेवः पृष्टं त्वधर्म इह देवमनुःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षिः समुद्रनिवहा वसनन्तु सन्ध्ये शेफः प्रजापतिरसौ वृषणौ च मित्रः
श्रोणीस्थलं मृगगणाः पदयोर्नखास्ते हस्त्युष्ट्रसैन्धवमुखागमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहु चारुरुयुग्मचरणं करुणाम्बुधे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाट्यसरित्समुदयस्तरवश्च रोमाजीयादिदौ वपुरनिर्वचनीयमीश ईदृग्जगन्मय वपुस्तव कर्मभाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वातालयाधिप नमोऽस्तु निरुन्धिरोगान् इति श्रीमन्नारायणीये विराट्देहस्य जगदात्मवर्णनं नाम षष्ठं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मकजगद्रूपेण जातः पुनः तस्योर्ध्वं खलु सत्यलोकनिलये जातोऽसि धाता स्वयं यं शंसन्ति हिरण्यगर्भमखिल यं शंसन्ति हिरण्यगर्भमखिलत्रैलोक्यजीवात्मकं यो भूस्फीतरजो विकारविकसन्नानासुसृक्षारसः सोऽयौ विश्वविसर्गदत्तहृदयः सम्पश्यमानः स्वयं बोधं खल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्थिवा तावत्त्वं जगतां पतेतपतपेत्येवं हि वैहायसी वाणीमेनमशिश्रवश्रुतिसुखां कुर्वन्स्तपः प्रेरणा कोऽसौ मामवदुत्पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यौ वर्षसहस्रमाततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयौ वैकुण्ठमेकाद्भुतम् माया यत्र कदापि नो विकुरुते भाते जगद्भ्यो बहिः शोकक्रोधविमोहसात्वसमुखा भावास्तु दूरं गताः सान्द्रानन्दझरी च यत्र परमज्योतिः प्रकाशात्मके तत्ते धामविभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन्नाम चतुर्भुजा हरिमणिश्यामा वदाति त्विषः नानाभूषणरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राप्त तथाविधोन्नतपदा दीव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नानादिव्यवधूजनैरभिवृता विद्युल्लता तुल्यया विश्वोन्मादनहृद्यगात्रलतया विद्योदिता शान्तरा त्वत्पादाम्बुजसौरभैककुतुका लक्ष्मी स्वयल्लक्ष्यते यस्मिन् विस्मयनीय दिव्यविभवन् तत्ते पदं देहि मे तत्रैवं प्रतिदर्शिते निजपदे रत्नासनाध्यासितं भास्वत्कोटिलसत्किरीटकटकाद्याकल्पदी प्राकृति
श्रीवत्साङ्कितमात्तकौस्तुभमणिच्छायारुणङ्कारणम् विश्वेशान्तवरूपमैक्षत विधिस्तत्ते विभो भातु मे कालाम्भोदकलाय कोमलरुचि चक्रेण चक्रन् दिशाम् आवृण्वानुमुदारमन्दहसितस्यन्दप्रसन्नाननम् राजत्कम्बु राजत्कम्बुगदारि राजत्कम्बुगदारि पङ्कजधर श्रीमद्भुजामण्डलम् स्रष्टुस्तुष्टिकरौ वपुस्तव विभो मद्रोगमुद्वासयेत् दृष्ट्वा संभृतसम्भ्रमः कमलभूस्त्वत्पादपाथोरुहे हर्षावेशवशौ वदो निपतितः प्रीत्या कृतार्थी भवन् जानास्येव मनीषितं मम विभो ज्ञानं तदापादय द्वैताद्वैतभवस्वरूप परमित्याचष्टतं त्वां भजे आताम्रे चरणे विनम्रमथतं हस्तेन हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिभिर्बन्धोऽपि सञ्जायते इत्याभाष्य गिरं प्रतोष नितरान् तच्चित्तगूढस्वयं सृष्टौ तं समुदैरयस्य भगवन्नुल्लासयोल्लाखताम् इति श्रीमन्नारायणीये हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोऽर्थरूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽथ सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च त्वजठरं समीयुः तदेदमेकार्णवमास विश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयद्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाथ दृष्टिम्
ततस्त्वदीया दयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानं तदेतदम्भोरुहकुड्मलन्ते कलेवरातो यतपथे प्ररूढं बहिर्निरीतं परितस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत् सम्फुल्लपत्रे नितराविचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्थमुत्थापितपद्मयोनिः अनन्तभूमा मम रोगराशिं निरुन्धि वातालयवास विष्णो इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रतिदिशौ विवृत्ताननः चतुर्वदनतामगदाद्विकसदष्टदृष्ट्यम्बुजाम् महार्णवविधूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयन् तव तनुं तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरै दृढसमाधिबन्धो लसत्प्रबोधविशदीकृतः स खलु पद्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुग्मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मठाम् इति द्रुहिणवर्णितस्वगुणबं हिमा पाहि मा लभस्व भुवनत्रयी रचन दक्षतामक्षतां ग्रहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवद्वखिलसाधनी मयि च भक्तिरत्युत्कटेत्युदीर्य गिरमादथा मुदितचेतसौ वेधसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलम् अतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजौ वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः
इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनम्। वैकुण्ठवर्धितबलोऽथ भवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान्। स्थास्नूनि भूरुहमयानि तथातिरश्च जातिं मनुष्यनिवहानपि देवभेदान्। मिथ्याग्रहास्मिमति रागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानूनः तेने त्वदीयचरणस्मरणविशुद्ध्यै। तावत्ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम्। ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम्। तावत्प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिहृदो भवदेकदेशः। नामानि मे कुरु पदानि च हाविरिञ्चेत्यादौ रुरोद किल तेन स रुद्रनामा। एकादशाह्वयतया च विभिन्नरूपं रुद्रविधाय दयिता वनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम्। रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घसम्पूर्यमाण भुवनत्रयभीतचेताः। मा प्रजा सृज तपश्चर मङ्गलायेत्याचष्टतं कमलभूद्भवदीरितात्मा। तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिरः क्रतुमनिः पुलः पुलस्त्यः। अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः। धर्मादिकानभिसृजन्नथ भिसृज धर्मादिकानभिसृजन्नथ कर्दमं च वाणीविधाय विधिरङ्गजसङ्कुलोऽभूत्। त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्चन्। वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजानन गणाः चतुराननोऽसौ। पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत्। जानन्नुपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तत्त्वभ्याम्। ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्द मारुतपुरेश निरुन्धिरोगान्। इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकादशं दशकं सनकादीनां वैकुण्ठप्रवेशवर्णनं। जय विजय शापवर्णनं। हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश। मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः।
भवद्दिदृक्ष भवद् भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धां तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोऽस्त्विति नेमतुस्तां तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य गीर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावथ काश्यपात्तौ सुरारिवीरावुदितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं वृषान्यरुन्धा निजवासनान्धौ तयोर्हिरण्याक्ष महासुरेन्द्रः रणाय धावन्नवाप्तवैरी भवत्प्रियांक्ष्मां सलिले निमज्य चचार गर्वाद् विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयं स्वां भक्तैकदृश्य सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ द्वादशं दशकम् स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां स्रष्टारमाप शरणं भवदङ्घ्रिसेवा तुष्टाशयमुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यविनिर्निमग्नाः कष्टं प्रजा सृजति मय्यविनिर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष गतितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटा सम्भवः शिशुकोलरूपी अङ्गुष्टमात्रा वपुरुत्पतितः अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भि सदृशः समजृम्भथास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तु मुच्चैः विस्मेरतां विधिरगात् सह सूनुभिः स्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किं भवेदचितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरघोरं तन्ते निनादमुपकर्ण्य जनस्तपस्तथाः जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तं तत्स्तोत्र हर्षुलमनाः परिणत्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वं
ऊर्ध्व प्रसारि परिधूम्रविधूतरोमा प्रोक्षिप्तवाल प्रोक्षिप्तवालधिरवाङ्मुखरो घोरघोणः तूर्णप्रदीर्ण जलदः परिपूर्ण दक्ष्णा स्तोतॄन्नीन् शिशिरयन् नवतेरिथत्वम् अन्तर्जलन् तदनु सङ्कुलनप्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलन्ते संवेशितां झटिति किटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटादंष्ट्राङ्गुरेण वसुधामदधा सलीलम् अभ्युद्धरन्नथ धरान् दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिक पीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्चन् क्रीडावराहवपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनम् भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम् हिरण्याक्षन्तावद्वरद भवदन्वेषणपरं चरन्तं सावर्ते पयसि निजजङ्का परिमिते भवद्भक्तो हिरण्याक्षन्तावद्वरद भवदन्वेषणपरं चरन्तं सांवर्ते पयसि निजजङ्घा परिमिते भवद्भक्तो गत्वा कपटपटुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमपि निन्दं स्तव बलम् समायावी विष्णुर्हरति भवदीया वसुमती प्रभो कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासाविति स मुनिना दर्शितपथः भवन्तं सम्प्रापद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तं दितिसुतमवज्ञाय भगवन् महीं दृष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्तामुत्पृथविधौ गदापाणौ दैत्ये त्वमपि हि विहितो नतगदः नियुद्धेन क्रीडन् खटकटरवोत्कृष्टवियता रणालोकौत्सुक्यान् मिलति सुरसङ्घे द्रुतममुं निरुन्ध्या सन्ध्यातः प्रथममिति धात्रा जगदिषे गदोन्मर्दे तस्मिंस्तव खलु ददायान्तीति भुवः गदाघातात् भूमौ झटिति पतितायामहः भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमऋषि दैत्ये विसृजति त्वयि छिन्दत्येन करकलितचक्रप्रहरणात्
समारुष्टो मुष्ट्या स खलु वितुदं स्त्वा समतनो गलन्माये मायास्त्वैखिल जगन्मोहनकरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्थमनसम् गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्तमसुरम् स्वपादाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं तव चरणपादप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितगतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्राः स्तुतिभिरन्युवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वपि कुशगणश्चक्षुषि धृतम् चतुर्होतारोघ्रं सृगपि गदने चोदर इडा ग्रहा जिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यौ वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखैर्मोदितमनाः मयि यस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ चतुर्दशं दशकं कपिलोपाख्यानम् समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्कजन्मा निजमन्तरमन्तराय हीनं चरितं ते कथयन् सुखं निनाय समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा कृतसर्गरसो निसर्गरम्यं भगवं त्वामयुतं समाश्रिषेवे गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितो लसिताननौ विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरित नारदोपदृष्टः समगात्कर्दममागति प्रतीक्षम् मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्याम् दृढशुश्रूषणया ददौ प्रसादं सकुनस्त्वदुपासनप्रभावात् दयिता कामकृते कृते विमाने वनिता कुलसङ्कुलो नवात्मा व्यहरद्देव पथेषु देवहूत्या शतवर्षमथ व्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयान समुद्यतोऽपि कान्ताहितकृत्वजननोत्सुको न्यगात्सीत् निजभर्तृगिरा भवन्निषेवा निरतायामथ देवदेवहूत्या कपिलस्य
त्वमजा यथा जनानां वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपादिशन् जनन्यै कपिलात्मा कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात् इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो। अथ पंच अथ पंच कपिलोप कपिलोप कपिलोपदेशः मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतघृदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः प्रकृतिमहदहङ्कारश्च मात्राश्च भूतान्यपि हृदपि दक्षाक्षी पूरुषः पञ्चविंशः प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदपि दशाक्षी पूरुषः पञ्चविंशः इति विदितविभागो मुच्यतेऽसौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगतगुणैर्खैर्नाज्यते पुरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तां भजेरन् मदनुभजन तत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपात्तैरसा विमलमतिरुपात्तैरासनाद्यैर्मद्दगं गरुडसमधिरूढम् दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगाधीः मम लीला कर्णनै मम गुणगणलीला कर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघप्रख्यचित्तानवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादि अहह बहुलहिंसा सञ्चितातः कुटुम्बं प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशतिः गृहसक्तो यातनामय्य भक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवति जठर खिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि बत मुह्यतेव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाथोपकामी मयि निहितमकामं कर्मतूदक्पथार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितवेद्यां देवहे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्या परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं
सकल भय विनेत्रीं सर्वकामोपनेत्री वदसि खलु दृढं त्वं तद्विधूय मायान् वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्व भक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशवन् इति श्रीमन्नारायणीये कपिलोपदेशन्नाम पञ्चदशं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।